नमस्कारः सर्। समग्र संस्कृतलोकः गर्वम् अनुभवति यत् भवद्भिः बहवः पुरस्काराः प्राप्ताः। तत्र प्रधानरूपेण फेलोशिप् आफ् साहित्य अकाडेमी इति, तदनन्तरं राष्ट्रपतिपुरस्कारः प्राप्तः, तदनन्तरं पद्मश्री पुरस्कारः प्राप्तः, पद्मभूषणपुरस्कारः अपि प्राप्तः। सर्वाधिकरूपेण इदं प्रथमतया भवद्भिः ज्ञानपीठपुरस्कारः प्राप्तः। तादृशानां मान्यानां प्रथितयशसां तत्र भवतां विद्वत्तल्लजानां महामहोपाध्यायानां सत्यव्रतशास्त्रिणां साक्षात्कारे स्वागतं व्याहरामि। अनुगृहीतोऽस्मि। तत्र भवता बहूनि काव्यानि विरचितानि, अन्येपि बहवः समीक्षात्मकविमर्शनग्रन्थाः विरचिताः। भवन्तः आत्मनः कविरूपेण मन्यन्ते अथवा विमर्शकरूपेण? उभयथापि इति मन्ये। तथापि कविरूपं मह्यं रोचतेतरं। तत्र भामः वचः प्रमाणम्। आलङ्कारिकेषु मूर्धन्यतमः स एवमाह। गुरूपदेशात् पाण्डित्यं सर्वेषां सुकरं नृणाम्। गुरूपदेशात् पाण्डित्यं सर्वेषां सुकरं नृणां काव्यं तु जायते जातु कस्यचित् प्रतिभावतः। सत्यं। तत्र जातु इति तेन उक्तं। जातु इति अव्ययं कदाचिदेव, तदपि कस्यचित् प्रतिभावतः। प्रतिभा हि ईश्वरप्रदत्तो गुणः। तर्हि सा एव शक्तिरिति कथ्यते। सा एव शक्तिरिति कथ्यते। मम्मटेन शक्तिः शक्तिः निपुणता लोकशास्त्रकाव्याद्यवेक्षणात् काव्यज्ञ शिक्षयाभ्यास इति हेतुस्तदुद्भवे इत्युक्तं। सत्यम्। एवमेव तत्र दण्डिनापि नैसर्गिकी च प्रतिभा। नैसर्गिक सत्यं। श्रुतञ्च बहु निर्मलम् अमन्दश्चाभियोगोश्च कारणं काव्यसम्पदः। यथा मम्मटेन तत्र हेतुः इति एकवचने पदप्रयोगः कृतः, एवमेव दण्डिनापि कारणम् इति एकवचने प्रयोगः। तर्हि संहत्य एतानि सर्वाण्यपि काव्ये प्रयोजनतां यान्ति। तत्र नैसर्गिकी प्रतिभा, प्रथमं तावत् प्रतिभा यदि प्रतिभैव नास्ति तर्हि कथं नाम काव्यसृष्टिः। तर्हि नैसर्गिकी च प्रतिभा, श्रुतं च तदनन्तरं श्रुतं भवति, अध्ययनमपि। तत्रापि निर्मलं बहु श्रुतं, श्रुतं च बहु निर्मलम्। अमन्दश्च अभियोगः, निरन्तरं काव्याभ्यासः, काव्यरचना, तदेतत् कारणं काव्यसम्पदः इति। तर्हि भवन्तः आत्मनः कविरूपेण मन्यन्ते वा विमर्शकरूपेण वा इति मम प्रश्नः। तर्हि मया तु उक्तमेव, तत्र उभयथापि तत्र कविरूपेणापि विमर्शकरूपेणापि, तथापि कविरूपं मम प्रियः। सामान्यरूपेण ये विमर्शकाः इदानीम् अद्य समाजे संस्कृतसमाजे सन्ति, ते कवित्वरचना दक्षाः न दृश्यन्ते। परन्तु भवत्सु विमर्शनात्मकशक्तिः अपरञ्च कवित्वरचनाशक्तिः अपि अस्ति इति मम महान् आनन्दः जायते अद्य। यतोहि भवतां विमर्शनात्मकग्रन्थः अपि मया दृष्टाः, भवतां कवित्वमपि मया पठितं। तत्र अत्यन्तविरलः एषः गुणः इति अहं मन्ये। प्रभोप्रसादः एव। धन्यवादः। मम काचन जिज्ञासा अस्ति, विदेशेषु अद्य संस्कृतस्य स्थितिः कीदृशी इति। यतोहि बहवः भारतदेशे ये छात्राः, ये अध्यापकाः सन्ति, ते न जानन्ति यत् विदेशेषु संस्कृतस्य स्थितिः कीदृशी इति। किं ते वैदेशिकाः संस्कृतपठनासक्ताः सन्ति? यदि ते वैदेशिकाः संस्कृतपठनासक्ताः तर्हि ते किमर्थं संस्कृतं पठन्ति? भवन्तः विभिन्नेषु देशेषु अभ्यागत आचार्यरूपेण आसन्।
अत्र अस्मिन् विषये भवतां कीदृशः अनुभवः वरीवर्ति इति कृपया वदन्तु। तत्र रुचीनां वैचित्र्यात् यथा कालिदासेन उक्तं तत्र पाश्चात्यानां जनानां वैदेशिकानां जनानां सामान्यतः संस्कृतिप्रवृत्तिः तत्र पूर्वजन्मसंस्कारः एव वा भवेत् यः तान् संस्कृताध्ययने प्रेरयति तत् स्वभावतः एव कदाचित् नैसर्गिकीप्रवृत्तिरेव तेषां संस्कृतं प्रति परिलक्ष्यते। तत्रापि समीचीनसंस्कृतज्ञाः सन्ति इति मन्ये। सन्ति ते संस्कृतविद्वांसः सन्ति। एकस्मिन् सन्दर्भे यावज्जीवं तैः स्वर्गवी परिशीलिता तथा परिशीलिता यथा सर्वानपि अस्मानपि भारतीयान् तत्र चित्रीयान् जनयति तादृशं पाण्डित्यं तेषाम् अवलोक्यते। तत् मया तु अत्र विषये ग्रन्थोऽपि एकः प्रणीतः। एवं वा? तत्र आङ्ग्लभाषया प्रणीतः संस्कृत राइटिंग्स ऑफ यूरोपियन स्कॉलर्स। बहुशः मम मनसि विचारोऽयं समुदितः पाश्चात्याः संस्कृतविद्वांसः इति सर्वेपि जानन्त्येव इति प्रकाशम्। परन्तु ते संस्कृतनिबन्धनेपि पटवः निपुणाः इति न बहुशः जनाः जानन्ति भारते। तैः नानाग्रन्थाः प्रणीताः संस्कृताः सम्पादिताः अनूदिताः। तत्र एकस्मिन् सन्दर्भे थाईलैंड देशे भवद्भिः एकः केनापि रचितः श्लोकः श्रावितः आसीत्। उभाभ्यां थाईलैंड देशे गतमासीत्। तस्मिन् सन्दर्भे एकः श्लोकः भवता श्रावितः आसीत् ग्रिफिथ इत्यस्य। ग्रिफिथ इत्यनेन रामायणम् आङ्ग्लभाषया अनूदितं। स तदानीं यदा तेन अस्य रामायणस्य अनुवादः प्रस्तुतः तदा स राजकीयसंस्कृतमहाविद्यालयस्य वाराणस्यस्य गवर्नमेंट संस्कृत कॉलेज इति उच्यते आङ्ग्ल्यां प्राचार्यः आसीत्। तदा तेन कार्यमिदं प्रारब्धं। तत्र एका शिला आसीत् तस्याम् उपविश्य तेन अनुवादकार्यं कृतं। तदा तेन यत् कार्यं तेन कृतं तस्य वर्णनं पद्येनैकेन कृतं। तमसा तटकोकिलेन यत् तमसा तटकोकिलेन यत् चरितं कूजितमूर्जितं हरेः तदिहैव निशीतता सुखं ग्रिफिथेनात्मगिराप्यगीयत। मनोहरं पद्यमिदम्। एवमेव तत्र मया एवं चिन्तितं प्रायशः वयं न जानीमः तैः संस्कृतेनापि साक्षात् किमपि निबद्धं वा न वा। तत्र एवम् अस्माकं भ्रान्तिरेव। परन्तु तैः संस्कृतेनापि बहु निबद्धं। यदा मम मनसि विचारोऽयं समुदितः तत्र तेषां मौलिकं यत् काव्यादिरचनम् अथवा ग्रन्थादिरचनं तत् विषयेपि अस्माभिः किञ्चित् ज्ञातव्यमेव। तदा मया कार्यमत्र प्रारब्धम्। अत्रत्याः नानाविद्वांसः मया परामृष्टाः यत् वैदेशिकैः विद्वद्भिः किमपि संस्कृतेन रचितं वा न वा। परन्तु अत्रत्याः विद्वांसः अत्र विषये सर्वथा स्वकीयाम् असमर्थतामेव प्राचीकटन् ते तु तैः किमपि संस्कृतेन निबद्धं वा इति मामेव ते पृष्टवन्तः। तदा मया उक्तं तत्र कथं तैः ये संस्कृतज्ञाः ये संस्कृत व्याकरणरचयितारः तत्र विट्नी इत्येवमादयः एवञ्च वैदिकव्याकरणरचयितारः मेक्डानल् इत्यादयः तर्हि ते संस्कृतवाङ्मये कृतभूरिपरिश्रमाः ते संस्कृतेन किमपि निबन्धुं न शक्नुयुः इति असम्भाव्यमेव।
तर्हि एतत् परिलक्ष्य मया अत्र स्वकीयः श्रमः प्रारब्धः। यदा किमपि साहाय्यं मया अत्रत्यैः विद्वद्भिर्न लब्धं तदा स्वकीयः एव प्रयासः मया अत्र विषये प्रादुष्कृतः। तेन च तादृशी सामग्री मया उपलब्धा या मम हृदयं सर्वथा आनन्दपाथोनिधौ न्यमज्जयत्। तत्र सन्दर्भमेकमत्र प्रस्तौमि। तत्र पाश्चात्यः पोलेण्ड् देशीयः एकः संस्कृतविद्वान् तत्र पद्धतिरियं यत् तत्रत्याः पाश्चात्याः कस्यापि महाजनस्य कस्यापि सन्यासिनः कस्यापि दिव्यपुरुषस्य जन्मदिनं नामदिनमिति रूपेण स्वकीयं जन्मदिनमिति कृत्वैव ते सम्मानयन्ति। नेम् डे इति ते कथयन्ति। तर्हि स्वकीयस्य गुरोः सीग् इत्यस्य जन्मदिनं तेन नामदिनमिति रूपेण परिलक्ष्य वर्धापनापत्रमेकं प्रेषितं। तत् पत्रं संस्कृते निबद्धमासीत्। ततः कञ्चन अंशं श्रावयितुमत्र इच्छामि। तत्पत्रं अंशतः पद्येन बद्धम् अंशतश्च गद्येन। तत्र गद्यभागं प्रथमतः उपस्थापयामि। एतत् पत्रं केन लिखितं, कस्मै लिखितं? तत्र शुष्केविच् इति नाम एकः पोलेण्ड् देशीयः विद्वान् इति। भवतेन लिखितं? नहीं, तेन शुष्केविच् इत्यनेन स्वगुरुम् उद्दिश्य पत्रं प्रेषितम्। अद्य खल्व अष्टाङ्गपातत्वेन गुरुं प्रणमामः। 2 वर्षे अस्माकं गुरुभिरध्याप्यमानानां पर्यायङ्गते। किन्तु संवत्सरयुगमात्रमूढं दुष्करं यदि सत्यविद्बुद्धिन्नकम्पाः संस्कृतविषयालवाले उपदेशप्रभृत्यध्यापनोत्सेकादिव्यापारशतपोषिताः शिष्यपादपास्तिष्ठामः। गुरुज्ञानसूर्यप्रभव वाग्विशेषरश्मिपुञ्जबलेन च लवमात्रशेषीकृतसूचिभेद्यान्धकाराः वर्तामहे। अथवा जातभेदावस्थान्तरत्वेन शुभोक्त्यादिमधुलालसाः पाठकमिलिन्दभूताः संस्कृतपुस्तकोद्यानेषु गुरुपादादिष्टमार्गः यथा सुखं पुष्पात् पुष्पं पतामः। एतत् प्रतीन्धन जनित हर्षशिखा प्राग्भारत्वे बृहद्भानुकल्पी भूता अपि न तावदाश्रयाश्रम यथार्थनामानं विदद्मः। अथ गुरुनामोत्सवदिने भक्तिबहुमानादि परिवारा साक्षादिव वपुष्मती कृतज्ञता शरदां शतं जीवत। सर्वाण्यपि रोगाध्यादिरूपाणि दुःखानि दीर्घायुस्तेजप्रभावोत्पादितोत्कटभयकान्तिशीकीकृतानि अतिमात्रबाधितविरोधिमनांसि दूरतो वर्तन्ताम् इत्यादिभिः स्वान्तारामप्रभवैराशीर्वादसुमनोभिरवतंस वेष्टितोत्तमाङ्गान् गुरून् कुर्मः। अत्यंत उत्तमा शैली अस्ति। तत्र बाणशैलीं स्मारयति। बाणस्य शैलीं स्मारयति। सत्यं तेषां परिश्रमः अत्यन्त प्रभूतः दृश्यते। अत्र ग्रन्थे मया नाना रचनाः तत्र यूरोपीयविद्वद्भिः याः निबद्धाः ताः सङ्गृहीताः स्वकीयैः टिप्पणादिभिश्च संयोजिताः। अत्यन्त आनन्दकरः विषयः एषः। तर्हि यूरोप् देशे तु संस्कृतस्य स्थितिः एवं दृश्यते, परन्तु भारते अद्य भारतराष्ट्रे संस्कृतस्य विकासः भवेदिति बहवः प्रयासरताः सन्ति, वयं जानीमः। भारतराष्ट्रे संस्कृतविकासः कथं भवेत्, किम् एतत् सर्वकारस्य दायित्वम् आहोस्वित् समाजस्य इदं दायित्वम् इति मम काचन जिज्ञासा। तत्र संस्कृतक्षेत्रे प्रविष्टानां विदुषां कीदृशं दायित्वम् अस्मिन् विषये वरीवर्तीति भवन्तः कृपया मन्ये प्रथमतस्तु संस्कृतविदुषां दायित्वमिदं। तत्र सर्वकारेण अत्र विषये साहाय्यादिकं यत् दीयते तत्तु
अस्ति एव तत्फले गृही दृश्यतेपि, परन्तु मूलतः अस्माकं संस्कृतज्ञानाम् इदं कर्तव्यं यद् जनाः संस्कृतमहत्त्वं बोध्याः। तत्र महानयं दायः अस्माकं पूर्वजानां यो दायः तैः अस्मासु सङ्क्रमितः, तर्हि सोऽयं दायः अन्येष्वपि सङ्क्रमितो भवेत् इति अस्माकं प्रथमकर्तव्यत्वेन आपतति। बहुशः जनाः न जानन्ति संस्कृतवाङ्मयस्य महत्त्वं, कियात् ज्ञानराशिः अत्र अस्ति। तर्हि प्रथमं ते बोधयितव्याः। तर्हि अज्ञानोपहतास्ते सन्ति। तर्हि तत्र कीदृशं दायित्वं तेषां, तैः किं कर्तव्यं? ते ये जनाः तेषु संस्कृतं प्रति रुचिः प्रथमं जनयितव्या। तत्र स्थाने स्थाने गत्वा प्रथमं ते संस्कृतासक्ताः भवेयुः। प्रथमं यदि एवं तेषां संस्कृतं प्रति उत्साहः वयं, तर्हि अन्येषु अपि तादृशः उत्साहः भवतु इति ईप्सितम् अस्माकं कर्म। तत्र अस्माभिः प्रवृत्तिमद्भिर्भवितव्यं, अहमेकया भवितव्यं। वयं केवलं वृत्त्यर्थमेव संस्कृतं न परिशीलयामः, संस्कृतं न पाठयामः, अपि तु अस्माकं कृते परममिदं लक्ष्यं स्यात्। संस्कृतस्य प्रचारस्य भवतु, सर्वत्रापि भवतु इति यदि अस्माकं मनसि दृढं निखातं भवति, तर्हि वयम् अत्र विषये आत्मानं धन्यं कलयिष्यामः। तैः प्रथमं संस्कृतिविषये चिन्तनीयं, संस्कृतरचनाः कर्तव्याः इति सर्वं तावत् संस्कृतं प्रति रुचिः भवेत्। रुचिर्भवेत्। प्रायशः जनाः न जानन्ति, संस्कृतमहत्त्वं न जानन्ति। तत्र विपुलम् अस्माकं वाङ्मयं। सत्यं। तत्र सर्वाण्यपि तत्र ज्ञानतत्त्वानि तत्र अवलोक्यन्ते। तत्र सत्यं। केचन तु संस्कृतज्ञाः संस्कृतरचनायामपि व्यग्राः सन्ति। अद्यत्वे संस्कृते समकालीनरचना या अद्य प्रचलति, तत्र भवतां कीदृशः उपदेशः वा सन्देशः वा? तत्र जनाः संस्कृतेन रचनाः प्रस्तुवन्ति इति शोभनमेव। यतः यदि वयमिदं कथयामः संस्कृतस्य प्रचारप्रसारो च भवतां, तर्हि संस्कृतस्य रचयितारः यदि संस्कृतेन ग्रन्थान् न रचयन्ति तत्तु न सम्यक् भवति। तर्हि प्रथमं ते संस्कृतेन स्वकीयान् ग्रन्थान् रचयन्तु। एवमपि दृश्यते यत् बहवः संस्कृतज्ञाः हिन्द्यादिभाषाभिः अथवा प्रादेशिकभाषाभिरेव स्वकीया रचना प्रस्तुवन्ति, संस्कृतेनैव। संस्कृते यदि स्वकीयाः रचनाः प्रस्तुयुः तर्हि शोभनतरं स्यात्। तत्र अद्यतनाः ये विषयाः तान् अवलम्ब्य ते स्वकीयान् ग्रन्थान् रचयन्तु। प्राचीनविषयान् एव। अर्थात् समकालीनसमाजे या घटना भवन्ति तान् दृष्ट्वा संस्कृतकविनापि तत्र प्रतिस्पन्दः प्रदर्शनीयः। तत्र एवं प्रयासं कुर्वन्त्यपि संस्कृतज्ञाः। ते अद्य संस्कृतपत्रपत्रिकासु यत् कथानिकाः जनैः विरच्यन्ते अथवा नवलिकाः नावल् इति एवञ्च कादम्बरी इति शब्दप्रयोगः प्रादेशिकभाषासु तत्कृते। सत्यं। तर्हि तत्र आधुनिकविषयान् अवलम्ब्य यदि
ताः विरच्यन्ते तर्हि शोभनं भवति। तत्कृते इदम् आवश्यकं। तत्र नवीनशब्दावली तत्र परिकल्पनीया भवति। यतः नवीनपदार्थानां कृते अथवा नवीनभावानां कृते संस्कृते शब्दाः न स्युः। यथा एक्स्रे इति, ICU इति इत्येवं कृते तत्र बहूनि खाद्यान्नानि सन्ति, पेयानि सन्ति। तर्हि तदर्थं संस्कृते शब्दाः न स्युः। यतः आङ्ग्ल्यामपि तादृशी स्थितिः। एक्स्रे इति यदुच्यते तत्र एक्स्रे यदा तत्र किरणविशेषः, तर्हि यदा अस्य किरणस्य आविष्कारः जातः तदा तस्य किं नामधेयं स्यात् इति चिकित्सकेषु महान् विमर्शः प्रवृत्तः। तदा तत्र अस्य किरणस्य तत् चिकित्सार्थम् उपयोगः भवतु इति प्रथमम् अस्माकं कर्तव्यं। तत्र नामधेयादिविषये तु पुनः चर्चां करिष्यामः इति कृत्वा प्रथमम् एक्स् इति रूपेण तस्य किरणस्य तस्य रश्मेः नाम कृतम् इति। एक्स् इति भवतु, कालान्तरे तत्र समुचितं नाम अपि तस्य कृते अस्माभिः अन्विष्येत। तर्हि एक्स् इति, तर्हि एक्स् इति नामैव जातं तस्य। एवमेव। तर्हि तत्र च यथा खाद्यान्नादिकृते यथा आइस्क्रीम् इति भवति, एवम् अन्यत् किञ्चित् तस्यापि कृते अद्यत्वे बालिकाश्च तदर्थे हठं कुर्वन्ति, वयं तद्रसमास्वादयामः इति, आस्वादयितुम् इच्छामः इति वा। तर्हि तत्कृते कः शब्दः स्यात्? तत्र नूतनशब्दकल्पना भवत्येव। एवमेव भाषान्तरेष्वपि नूतनशब्दकल्पना भवति, आङ्ग्ल्यामपि भवति। रचनाः भवन्ति चेत् नूतनशब्दकल्पनापि भवत्येव। यथा आङ्ग्ल्यां तत्र प्रतिवर्षं 10,000 नूतनाः शब्दाः समावेश्यन्ते। यत्र तदा तथैव तस्य शब्दकोशपरिवृद्धिः भवत्येव। यदि कापि भाषा जीविता भवति तर्हि नूतनशब्दानाम् आविष्कारः निरन्तरं भवत्येव। एवं संस्कृतेपि एवं सञ्जातमेव। तत्र इदमेव प्रमाणं संस्कृतस्य लोकभाषात्वे। केचन जनाः कथयन्ति संस्कृतं कदापि लोकभाषा नासीत्, केवलं कल्पितैव इयं भाषा केनापि वर्गविशेषेण स्वस्य प्रभुत्वस्य स्थापनाय इयं कल्पिता। यतः अन्ये बहवः इमां भाषां न जानीयुः, तर्हि विचित्रीयं काचन भाषा इति तस्याः भाषायाः प्रयोगेण स्वकीयं वैशिष्ट्यं प्रख्यापयितुम् इयं कल्पिता इयं भाषा, न तु तत्र स्वाभाविकी इति। तत्र इदमेव प्रमाणं, तच्च प्रबलं प्रमाणं यत् संस्कृतेनापि भाषान्तरेभ्यः नानाशब्दाः परिगृहीताः। ततः उदाहरणरूपेण तत् कतिपयशब्दान् अहं प्रस्तौमि। यथा तत्र लवणाकर कृते रुमा शब्दः, रुमा इति, रुमा स्यात् लवणाकरे इति अमरकोशः। तत्र रुमा इति रोमशब्दः एव। तत्र भारतीयैः लवणस्य उत्खननं वैदेशिकेभ्यः शिक्षितं, रोमदेशीयेभ्यः। अत एव रुमा इति शब्दः, रुमा स्यात् लवणाकरे। एवमेव तत्र बन्दिशब्दोऽपि वैदेशिकः, बन्दी इति पारस्यशब्दः। स च शब्दः अन्येषां तज्जन्यानां शब्दानां कृते मूलभूतः सञ्जातः। यथा बन्दिगृहं, बन्दिकरणं, एवञ्च तथा एवं म्लेच्छशब्दोऽपि तादृशः। म्लेच्छ इति धातुः धातुपाठे पठितः। तस्य च अर्थः कः इत्यपि विस्मयजनकं स्यात्। म्लेच्छ अव्यक्ते शब्दे
अव्यक्ते शब्दे म्लेच्छ म्लेच्छः वैदेशिकः वैदेशिकः यदा ते अत्र भारते आयाताः तदा भारतीयैः यत् ते कथयन्ति स्म तत् सम्यक् न अवबुध्यते स्म। तेषां कृते यानी तेषां भाषा तेषां वचांसि अव्यक्तान्येव आसन्। अव्यक्तानि, ओहो। अतः अव्यक्ते शब्दे इति। अव्यक्ते शब्दे यवनशब्दोऽपि तादृशः। अत्र यवनशब्दः ये जनाः पुरा आयोना इति द्वीपविशेषः ग्रीस् इत्यस्य समीपे एव आयोना IONA इति रूपेण तस्य उच्चारणं भवति। तत्र आयोना यवनरूपेण परिणतः। तत्र यवनशब्दः तादृशः। एवं तत्र बहवः शब्दाः। ये वैदेशिकाः ते सर्वेपि यवनाः अत्र सर्वे यवनाः। एवं मौहम्मदाः अपि तुर्की इति देशात् ये समागताः तेपि यवनाः सर्वेपि यवनाः। ये अभारतीयाः ये सन्ति ते सर्वेपि यवनाः। क्षीणाम्बरम् इति यदुच्यते तत्र एवं यवनशब्दः तत्र मूलरूपेण अत्र यदा संस्कृतेन परिगृहीतः तदनन्तरं सशब्दोऽपि अन्येषां तज्जन्यानां शब्दानां कृते मूलं सञ्जातः। यथा यवनानि इति यवनाल्लिप्याम् इति यवनानां लिपिः इति यवनानि यवनाल्लिप्यम् इति वार्तिकम्। तत्र अयं शब्दः पाणिनि परतरे काले प्रयोगम् अवतीर्णः। अत एव वार्तिककारेण उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञाः मनीषिणः इति वार्तिकविषये उच्यते। तत्र अनुक्तानामपि यत्र चिन्तनं भवति तत्र अनुक्तोऽयं शब्दः। तत्र यवनानि इति शब्दः तदानीं पाणिनिकाले कदाचित् प्रचलितः न स्यात्। यतः यवनाः ग्रीसदेशीयाः वा अन्ये वा भारतीयाः कालान्तरे अत्र आगताः। सत्यं संस्कृतेन अनेन ज्ञायते भवतां कथनेन यत् संस्कृतेन अन्यभाषाभ्यः अपि बहवः शब्दाः ये अस्माकं ज्योतिषशास्त्रविषयकाः शब्दाः विशेषतः अत्र नक्षत्रशास्त्रविषयकाः शब्दाः बहुशः ते शब्दाः तत्र ग्रीस् शब्दाः एव तेषामेव परिवर्तितं रूपं। यथा होरा शब्दः इति तत्र ओरा इति तत्र ग्रीस् भाषायाम् अयं शब्दः। एवञ्च तत्र ये मुद्राविषयकाः शब्दाः भूयान् शब्दराशिः तादृश एव यः संस्कृतेन भाषान्तरेभ्यः परिगृहीतः। सत्यं कदाचित् एवं केचन कथयन्ति पूजाशब्दः द्रविडभाषातः संस्कृतेन गृहीतः। पूजा इति तत्र सुनीतिकुमारचाटुर्या महाभागानामिदं मतं पूचे इति तमिळभाषायां पुष्पकर्म इति पूचे इति पुष्पकर्म इति शब्दः। पूर्वं तावत् तु होमादीन विधिना तत्र पूजादिकं प्राकृतभाषाभ्यः अपि बहवः शब्दाः अत्र समागताः। तत्र पाणिनिरेव तत्र प्रमाणं यथा पाणिनिसूत्रमस्ति गेहे कः ग्रहधातोः क प्रत्यये कृते गृहमिति रूपं। तर्हि पाणिनिः गृहरूपं गृहशब्दस्य सिद्धिं तु तत्र निर्दिशति, परन्तु तत्र कस्मिन् अर्थे गेहे इति। गेहशब्दस्य सिद्धिस्तस्य न अभिप्रेता। तद् गेहरूपम् इति कथं निष्पद्यते इति तद्विषये न शक्यमपि आह। गृहशब्दविषये आह कुतः यतः गेहशब्दः गृहशब्दस्यैव परिवर्तितुं तत्र एवं यदा या कापि भाषा लोकभाषा भवति तत्र परिवर्तनं भवत्येव, तदेव तस्य लोकभाषात्वे प्रमाणं। भवेद्वर्णागमाद् हंसः सिंहो वर्णविपर्ययात् गूढोत्मा वर्णविकृतेः वर्णनाशात् पृषोदरम्। एतत् सर्वमपि संस्कृते सञ्जातमेव। अतएव पृषोदरादीन् यथोपदिष्टम् इति पाणिनिवचः। पृषोदर पृषदुदर इति शब्दस्य कृते पृषोदर शब्दः
पृषदुदरमिति पतदञ्जलिः इति स्थाने पतञ्जलि इति शब्दः पतदञ्जलिः। तर्हि एवं यान्यपि निपातनानि ये शब्दाः निपातनरूपेण आचार्येण निर्दिष्टाः ते तादृशा एव शब्दाः यत्र किमपि अथवा कोऽपि प्रमाद एव, अत एव ते सर्वेपि स्वीकर्तव्याः। यथोपदिष्टं यथा उपदेशाद्योच्चारणम् इति भवति यथा आचार्येण उच्चारिता तथैव परिगृहीतव्याः इति भवति। यथा मयूरव्यंसकादिषु च इति। मयूरव्यंसकादित्वं मयूरव्यंसकादि किं नाम तत्र वैशिष्ट्यं तस्य तत्र निपातनमिदं मयूरव्यंसकादयः निपातिताः। तत्र द्विविधं तत्र वैशिष्ट्यं भवति यदि अथवा प्रमादः इति प्रमादशब्दः अथवा अपभ्रंशः इति यः कोऽपि शब्दः तत्र कृते प्रयोक्तुं शक्यः। यथा मयूरव्यंसकः व्यंसक इति गुणवाची शब्दः तस्य गुणवाचिनशब्दस्य समासे प्रथमप्रयोगः उचितः। व्यंसकमयूर इति उचितं परन्तु तत्स्थानेपि मयूरव्यंसक इति उच्यते। एवञ्च मयूरव्यंसक आदिषु च आदि शब्देन अन्येपि शब्दाः अभ्यूहितुं शक्याः। यथा उच्चावचशब्दः इति उच्चावचशब्दः तस्य किं नाम वैशिष्ट्यम् उच्चावचशब्दः न सामान्यशब्दः तत्र यदि समासे यच्छब्दप्रयोगः विग्रहे तद्भिन्नशब्दप्रयोगः। यथा उदक्च अवाक्च इति उच्चावचम्। उच्चावचम् उच्च न अवच तर्हि उदक् शब्दस्य स्थाने उच्च इति शब्दस्य प्रयोगः। तर्हि उदक्च अवाक् शब्दस्य स्थाने अवच शब्दस्य प्रयोगः। तर्हि इदम् उच्चावच इति भवति। तर्हि एते ये सर्वेपि शब्दाः निपातन इति शब्देन पाणिनिना अभिहिताः ते सर्वेपि शब्दाः तत्र किञ्चिदपि अनौचित्यमस्त्येव, अत एव ते सर्वेपि स्वीकर्तव्याः इति तेन यथोपदिष्टमिति यथा उक्तं ते सर्वेपि तत्र प्रयोक्तव्या एव, न तत्र कश्चन प्रमादः परिकल्पनीयः इति सिद्धान्तः वैयाकरणानामपि सिद्धान्तः। अत एव यथा उक्तं भवेद्वर्णागमात् सिंहः भवेद्वर्णागमात् हंसः। हंस इति अत्र हन् धातुः रूपमिदं तत्र सकारस्य आगमः वर्णागमः वर्णस्य सकारस्य आगमः इति अतेन हंसशब्दः। भवेद्वर्णागमात् हंसः। सिंहो वर्णविपर्ययात् सिंहः हिंसति तत्र हिंस धातु तत्र हिंसस्य सिंहः इति भवति। गूढोत्मा न प्रकाशते तत्र गूढोत्मा वर्णविकृतेः गूढ आत्मा इत्यस्य स्थाने गूढोत्मा वर्णविकृतेः वर्णनाशात् पृषोदरं वर्णनाशात् दकारस्य लोपः तेन पृषोदरम् इति भवति। पृषोदरादीनि इति